देवाः शान्तिः ब्रह्म शान्तिः सर्वगं शान्तिरेव शान्तिः क्षामा शान्तिरेधिः यतो यतः समेहस ततो न अभयं कुरुः षण्णः कुरुः पद्याभ्योऽभ्यनः पशुभ्यः सुशान्तिर्भवतु। ॐ शान्तिर शान्तिर शान्तिर्भवतु। ॐ सर्वारिष्ट शान्तिर्भवतु। ॐ तुष्टिरस्तु। ॐ ज्ञानम् अस्तु। ॐ बलम् अस्तु। ॐ सौभाग्यम् अस्तु। ॐ श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ हिरण्यगर्भाभ्यां नमः। ॐ मातापितृचरणकमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ सर्वाभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिदा श्रीमन्महागणाधिपतये।